महागणपते तुभ्यं नरसिंहस्वरूपिणे नमो भक्तार्तिशमन त्रैलोक्यं मङ्गलं कुरु। रात्रिर्गता सवितृसूतकराभिमृष्टा पूर्वाङ्गनारुणकरैरभिरञ्जिताद्य प्रासादनीडविहगाः सहसा प्रबुद्धाः कूटस्थकूटजगतः कुरु सुप्रभातम्। कूजन्ति कोकिलगणा मधुरं प्रभाते गायन्ति मञ्जुमधुपाः कुसुमेषु दृप्ताः अम्भोरुहाणि विकसन्ति हि सूर्यसङ्गात् श्रीनारसिंह जगतः कुरु सुप्रभातम्। प्राच्यामुदेति सविता किरणैः प्रकामम् प्रोल्लासयन् विकच पद्मकुलानि नित्यम् प्रोत्साहयन् धरणिदेवकुलं नितान्तम् योगीन्द्रसिंह जगतः कुरु सुप्रभातम्। नक्षत्रजातमखिलं गगने विलीनम् भेरी मृदङ्गनिनदा मधुरं प्रवृत्ताः स्तोतुं तवामितगुणान् सुजनाः समेताः लक्ष्मीनृसिंह जगतः कुरु सुप्रभातम्। पार्श्वस्थतीर्थजलशीकरवाहिवातः सेवापरः कुसुमगन्धविमिश्रितोऽसौ वाति प्रियं सुजनदुःखनिवारणार्थं कूटस्थकूटजगतः कुरु सुप्रभातम्। योगीन्द्रसिंह करुणाकर विश्वमूर्ते गोविन्द केशव विभो विबुधाधिपेन्द्र लक्ष्मीश विघ्नहर माधव वासुदेव श्रीनारसिंह जगतः कुरु सुप्रभातम्। प्रह्लाद दुःख विजिहीर्षुरनाथ नाथ स्तम्भं विभिद्य निरगा विनिहत्य शत्रुं प्रादर्शयः परहिताचरणैकनिष्ठां योगीन्द्रसिंह जगतः कुरु सुप्रभातम्। देवस्य यस्य मुखपद्ममभूद्गजेन्द्र सिंहेन्द्रयोः सदृशमुत्कच पद्मकान्ति कण्ठादधो मनुजदेह समानरूपम् लक्ष्मीनृसिंह जगतः कुरु सुप्रभातम्। कूटस्थभूमि विबुधान् तपसि प्रवृत्तान् सन्दृश्य कूटमहिमानमचिन्त्य वीर्यम् देवर्षि नारदमुनिस्तपसि स्थितोऽभूत् कूटस्थकूटजगतः कुरु सुप्रभातम्। कम्पनात्सपदि विप्रगणाश्च भीताः। संश्रुत्य वाचमशरीरविनिर्गतान्ते देवर्षि नारदमुनिं शरणं प्रयाताः। श्रीनारसिंह जगतः कुरु सुप्रभातम्। संस्थाप्य देवममरार्चितपादपद्मम् बोधिद्रुमस्थनृहरिं बहुधाभिपूज्य आचन्द्रतारवसतिं समुनिर्ययाचे योगीन्द्रसिंह जगतः स्नोपले प्रकटतामभजद्ययित्थम् भक्तेष्टमोक्षवरदं प्रथितप्रभावम् लोका वदन्ति खलु तं नरसिंहरूपम् कूटस्थकूटजगतः कुरु सुप्रभातम्। चक्रेव गाहनकृतामरिरोगनाशम् शङ्खेव गाहनकृतामपि पाप ब्रह्मेश वन्द्यनृहरौ श्रुतिगेयकीर्तौ बाहुद्वये प्रविलसद्वरचक्रशङ्खे अन्तर्गतो वसति कुञ्जरवक्त्रदेवः योगीन्द्रसिंह जगतः कुरु सुप्रभातम्। निर्वैरभावमधिगत्य गजः स सिंहः यत्रास्ति तत्र विबुधाधिपगच्छ शीघ्रम् स्वप्नेऽन्यवेदि गणपेन स भट्टयित्थम् लक्ष्मीनृसिंह जगतः कुरु सुप्रभातम्। प्राचीमुखो गजमुखं खलु पश्चिमस्थं सिंहो विलोकयति गूढतयात्र देवः एवं हि मन्त्रिमुखतः श्रुतवान् स भट्टः कूटस्थकूटजगतः कुरु सुप्रभातम्। पाणिः योगीन्द्रसिंह जगतः कुरु सुप्रभातम्।